बिल्वाष्टकं त्रिदलं त्रिगुणाकारम् त्रिनेत्रं च त्रयायुधम् त्रिजन्मपापसंहारम् एकबिल्वं शिवार्पणम् त्रिशाखे बिल्वपत्रे श अयसिध्रे कोमले शुभे शिवपूजां करिष्यामि एकबिल्वं शिवार्पणम् अखण्डबिल्वपात्रेण पूजिते नन्दिकेश्वरे सुद्ययन्ती सर्वपापेभ्यो एकभिल्वं शिवार्पणम् शालिग्रामशिलामेकां विप्राणां जातुर्पये मयज्ञमहापुण्यम् एकबिल्वं शिवार्पणम् दन्तिकोटिसहस्राणि वाजपेयशतानि च कोटिकन्यामहादानम् एकबिल्वं शिवार्पणम् लक्ष्म्याः स्तनत उत्पन्नम् महादेवस्य च प्रियं बिल्ववृक्षं प्रयच्छामि एकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम् मूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपिणे अग्रता शिवरूपाय एकबिल्वं शिवार्पणं बिल्वाष्टकमिदं पुण्यं या पठेक्षिवसन्निधो सर्वपापविनुर्मुक्ता शिवालोकमवाप्नुया अथ श्री बिल्वाष्टपूर्ण आपल्या समर्पण मराठी चॅनलचा व्हिडिओ आवडल्यास लाईक सबस्क्राईब व शेअर करायला विसरू नका व नवीन व्हिडिओसाठी बेल ऐकॉन प्रेस करा धन्यवाद